श्रीमदाञ्जनेयस्तोत्रम् प्रसन्नाङ्गरागम् प्रभाकाञ्चनाङ्गम् जगद्भीतिसौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिम् भजे वायुपुत्रं पवित्रामित्रम् भजे पावनं भावनानीत्यवासं भजे बालभानुं प्रभाचारुभासं भजे छिन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे वायुपुत्रं भजे वायुपुत्रम् भजे वायुपुत्रं भजे वायुपुत्रम् भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षम् भजे रामनामाति सम्प्राप्त रक्षम् कृताभिलनादं क्षितिक्षिप्तप्रादं घनक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितस्मं जय श्रीसमेतं भजे रामदूतम् भजे वायुपुत्रं भजे वायुपुत्रं भजे वायुपुत्रं भजे वायुपुत्रम् चलद्वालघातं भ्रमचक्रवाळं कठोराट्टहासम् प्रभिन्नाब्जजाण्डं महासिंहनादा द्विषीर्ण त्रिलोकम् भजे चाञ्जनेयम् प्रभुं वज्रकायम् रणेभीषणे मेघनादे सनादे सरोषे समारोपिते मित्रमुख्ये खगानां घनानां सुराणां च मार्गे नटन्तं वहन्तं हनूमन्तमीडे भजे वायुपुत्रं भजे वायुपुत्रं भजे वायुपुत्रं भजे वायुपुत्रम् कनद्रत्नजम्भारिदम्भोळिधारं कनद्दन्तनिर्धूतकालोग्रदन्तं पदाघातभी रणक्षोणिदक्षं भजे पिङ्गळाक्षं महाग्राहपीडां महोत्पादपीडां महारोगपीडां महातीव्रपीडां हरत्यासुते पद् पद्मानुरक्तो नमस्ते कपि श्रेष्ठ राम प्रियो यः भजे वायुपुत्रम् भजे वायुपुत्रम् भजे वायुपुत्रम् भजे वायुपुत्रम् सुधा सिन्धुमुल्लङ्घ्यनाधोऽग्रदीप्तः सुधा चौषधीस्ता प्रभाव क्षणद्रोणशैलस्य सारेण सेतुम् स्वयं भूस्वयं कस्पमर्धकपीन्द्र निरातङ्कमावि स्यलङ्कां विशङ्को भवानेव सीतातिशोकापहारि समुद्रान्तरङ्गादि विनिद्रं विलङ्घ्यो स्तुतामर्त्यसङ्घ भजे वायुपुत्र भजे वायुपुत्रं भजे वायुपुत्रं भजे वायुपुत्रम् रमानाधराम क्षमानाधराम अशोकेन शोकं विहाय प्रहर्षं वनान्तर्घनं जीवनं दानवानाम् विपाट्य प्रहसात् हनुमान् त्वमेव जराभारतो भूरिपीडां शरीरे निराधारणारूढाढ प्रतापे भवत्पादभक्तिं भवद्भक्तिरक्तिम् कुरु श्रीहनुम प्रभो मे दयालो भजे वायुपुत्रं भजे वायुपुत्रम् भजे वायुपुत्रं भजे वायुपुत्रम् महायोगिनो ब्रह्म रुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मातृसेनित्यमेव प्रसीदप्रभो वा नरेन्द्रो नमस्ते नमस्ते महासत्ववाहायतुभ्यं नमस्ते महावज्रदेहायतुभ्यं नमस्ते परिभूतसूर्यायतुभ्यं नमस्ते कृतामर्त्यकार्यायतुभ्यम् नमस्ते सदा ब्रह्मचर्यायतुभ्यं नमस्ते सदा वायुपुत्रायतुभ्यं नमस्ते सदा पिङ्गलाक्षायतुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्गप्रयान्तम् प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मर्त्यः पठन्नस्नतोऽपि प्रमुक्ता घजाला सदा सर्वदा रामभक्तिं प्रयाति भजे वायुपुत्रं भजे वायुपुत्रं भजे वायुपुत्रं भजे वायुपुत्रम्